सर्वेभ्यो नमः। सारस्वतग्रन्थाध्ययनमाला इति शीर्षिकायां या कार्यशाला आरब्धा तत्र द्वितीये कुसुमे मानमेयोदयग्रन्थस्य पाठः प्रचलति। तत्र एतावता शब्दपरिच्छेदान्तः भागः परिसमाप्तः। अद्यावधि अर्थापत्तिपरिच्छेदम् अस्मान् बोधयन्ति कार्तिकाचार्याः। एते तावत् चिन्मय विद्यापीठे असिस्टेंट प्रोफेसर रूपेण कार्यं कुर्वन्तः सन्ति। एतेषां महेश्वरनाचार्याणाम् अन्तिके तनाली परीक्षा समाप्ता। तान् वेदविज्ञानशोधसंस्थानपक्षतः वेदविज्ञानगुरुकुलपक्षतः कर्णाटकविश्वविद्यालयपक्षतश्च स्वागतीकरोमि। आरम्भं कुर्मः आचार्य। आरब्धुं शक्यते। अस्तु। ओम श्री गुरुभ्यो नमः। आचार्यमतपाथोद्धौ बालानपि निनीशतां धीमतां कोऽपि गोपालपोतः पोत इवास्तु नः। मानमेयोदये प्रमाणभागे अर्थापत्तिप्रमाणस्य निरूपणम् आरभ्यते। मम ध्वनिः स्पष्टः इति भाति। ग्रन्थः साक्षात् आरभ्यते। अर्थापत्तिप्रमाणस्य निरूपणम्। तत्रेयम् अस्मिन् भागे प्रथमा कारिका अन्यथानुपपत्त्या यदुपपादककल्पनं तदर्थापत्तिरित्येवं लक्षणं भाष्यभाषितम्। शाबरभाष्ये अर्थापत्तिप्रमाणस्य यत् लक्षणम् अर्थापत्तिप्रमायाः यल्लक्षणम् उक्तं तदस्यां कारिकायां संगृह्यते। अर्थापत्तिप्रमायाः लक्षणम् अन्यथानुपपत्त्या यत् उपपादककल्पनम्। अत्र आरम्भे एव इदं ज्ञातव्यम्। अर्थापत्तिः इति अयं शब्दः प्रमायाम् अपि प्रयुज्यते, प्रमाणे अपि प्रयुज्यते शास्त्रकारैः, परन्तु व्युत्पत्तिभेदेन विग्रहभेदेन। अर्थस्य आपत्तिः अर्थापत्तिः, आपत्तिः इति शब्दस्य कल्पनं प्रमा इत्यर्थः। तर्हि अर्थस्य आपत्तिः इति विग्रहं कृत्वा अयम् अर्थापत्तिशब्दः प्रमापरः भवति। अर्थस्य आपत्तिः कल्पनं कल्पनाज्ञानं यस्मात् तत् अर्थापत्तिः इत्येवं प्रमाकरणपरतया अपि अर्थापत्तिशब्दः प्रयोक्तुं शक्यते। इदानीं तु अत्र अर्थापत्ति प्रमा नाम का इति अत्र उक्तमस्ति। अन्यथानुपपत्त्या यत् उपपादककल्पनम् अर्थापत्तिः इति। अर्थापत्तिप्रमायाः लक्षणम् उक्तम्। उपपादककल्पनम् अत्र अन्यथानुपपत्त्या इति वर्तते। अनुपपत्तिशब्देन अन्यथानुपपत्तिशब्देन अर्थापत्तिप्रमाणम् उच्यते। तृतीया वर्तते अनुपपत्त्या इति। तृतीयायाः करणत्वमर्थः। तर्हि अन्यथानुपपत्तिः करणं। किं प्रति अन्यथानुपपत्तिः करणम्? उपपादककल्पनं प्रति। तर्हि उपपादककल्पनम् अत्र कार्यं। कल्पनम् इत्यस्य प्रमा। उपपादकं नाम किम् इति अग्रे उच्यते। तथा च उपपादकविषयकप्रमा। उपपादकविषयकप्रमा एव अत्र उपपादककल्पनम् इत्यनेन विवक्ष्यते। तर्हि तादृश अन्यथानुपपत्तिरूपप्रमाणेन विषयकप्रमा या जायते सा प्रमा अर्थापत्तिः इति शब्देन उच्यते। एतादृशं स्वरूपम् एतादृशं लक्षणम् अर्थापत्तिप्रमायाः भाष्ये शाबरभाष्ये उक्तमस्ति। भाष्यभाषितम् इति स्पष्टम्। अस्तु, इदानीं सामान्यतः उदाहरणं वदामि, तेन इदं स्पष्टं भवति, अग्रे च स्पष्टीक्रियते च। कश्चन पुरुषः देवदत्तः प्रकृते जीवति वा न वा इति कश्चन सन्दिहानः ज्योतिषप्रमाणेन अथवा ज्योतिषप्रमाणावगतेन लिंगेन देवदत्तः
कुत्रचित् जीवति इति अवगत्य देवदत्तस्य गृहम् आगतः देवदत्तं द्रष्टुं। देवदत्तस्य गृहे च देवदत्तः अनेन पुरुषेण न उपलब्धः। तदानीं सः कल्पयति देवदत्तः जीवन् तु वर्तते, आगमप्रमाणेन इदम् अवगतं देवदत्तः क्वचित् जीवति इति। आगमप्रमाणमूलेन अनुमानेन अवगतं देवदत्तः क्वचित् जीवति इति। स च गृहे न उपलभ्यते, तर्हि अवश्यं बहिः स्यादेव सः, बहिरस्ति सः इत्येवं सः कल्पयति। तर्हि अत्र एकं प्रमाणम्, एका च प्रमा। प्रमाणम् अत्र किं भवति इति चेत् अनुपपत्तिरेव प्रमाणं। प्रमा च का भवति इति चेत् उपपादकविषयकप्रमा इति चेत् देवदत्तः बहिरस्ति इति यत् ज्ञानं, देवदत्तस्य बहिरस्तित्वज्ञानम् एव अत्र प्रमा अर्थापत्ति प्रमा भवति। अस्तु, तर्हि अत्र अनुपपत्तिः नाम कीदृशी अनुपपत्तिः अत्र विवक्षिता इति चेत् अत्र उच्यते तत्र च प्रमाणद्वयविरोधः अनुपपत्तिः इति उच्यते इति। प्रकृते श्लोके अन्यथानुपपत्त्या इति तृतीयान्तशब्देन कारणत्वेन निर्दिष्टं किम् इति चेत् विरोध एव। प्रकृते प्रमाणं किं भवति? विरोधः। प्रमाणद्वयविरोधः एव प्रकृते कारणम्। तर्हि प्रमाणद्वयविरोध एव अन्यथानुपपत्तिः। तादृश अन्यथानुपपत्त्या एव प्रकृते देवदत्तस्य बहिरस्तित्वज्ञानं जातमस्ति इति आशयः। अस्तु, अस्यापि कः अर्थः? प्रमाणद्वयविरोधः इत्यस्यापि कः अर्थः इत्येतत् चिन्तनीयमस्ति। तदेव अग्रे उच्यते। तेन एवं लक्षणं शिक्षणीयं साधारणप्रमाणानाम् असाधारणमानतः विरोधात् अविरुद्धांशे धीः अर्थापत्तिरिष्यते। अग्रिमम् अपि श्लोकं पठामि। यथा जीवनमानस्य गृहाभावप्रमाणतः विरोधात् कारणीभूतात् बहिर्भावस्य कल्पनम्। अर्थापत्तेः लक्षणं निष्कृष्टमुच्यते। अर्थापत्ति प्रमाणस्यापि लक्षणं निष्कृष्टम् अनेन ज्ञातं भवति, प्रमायाः अपि लक्षणम् अनेनैव ज्ञातं भवति। तस्य उदाहरणम् अग्रिमश्लोकेन च स्पष्टीकृतमस्ति। अस्तु, कः आशयः? अत्र प्रमाणद्वयविरोधः इत्यनेन किं विवक्षितम् इति चेत् एकस्य साधारणप्रमाणस्य यदि असाधारणप्रमाणेन सह विरोधः भवति चेत् सः विरोधः एव प्रमाणं भवति। प्रमाणं भूत्वा सः कञ्चन अर्थं कल्पयति सः पुरुषः, एतादृशविरोधः यस्य भवति। अस्तु, तर्हि प्रकृते किम् अत्र साधारणप्रमाणम् इति विवक्षितम्, असाधारणप्रमाणं च किं विवक्षितम् इति चेत् अत्र पश्यतु। अत्र गणितागममूलम् अनुमानप्रमाणम् अत्र साधारणप्रमाणम् इत्यनेन विवक्षितमस्ति। असाधारणप्रमाणम् इत्यनेन अत्र किं विवक्षितम् इति चेत् अनुपलब्धिप्रमाणम्। अत्र इदमपि ज्ञातव्यमस्ति। अत्र सर्वत्रापि यदा प्रमाणयोः विरोधः इति व्यवहारः क्रियते तदानीं प्रमाणशब्देन प्रमा स्वीकर्तुं शक्यते। प्रमयोः विरोधः, प्रमाणशब्दस्य प्रमापरतयापि प्रयोगः अस्ति। अतः प्रमाणयोः विरोधः करणं तदेव अर्थापत्तिप्रमाणम् इति यदा व्यवहारः तदानीं प्रमयोः विरोधः। परन्तु एतावता प्रमाकरणयोरपि विरोधो भवत्येव प्रमाद्वारा। अतः उभयथापि प्रयोगः साधुरित्येव वक्तव्यम्। ज्ञानयोः प्रमयोः विरोधो वा भवतु, तद्वारा तयोः करणयोः विरोधो वा भवतु, तथा व्यवहर्तुं तु शक्यते। अस्तु, तर्हि प्रकृते इदानीं कीदृशी स्थितिः वर्तते? देवदत्तः
जीवति वा न वा इति कस्यचित् सन्देहः आसीत्। सः ज्योतिष्कस्य कस्यचित् सविधे गतवान्। ज्योतिष्कः तस्य जातकं दृष्ट्वा किञ्चित् गणितागमेन ज्योतिष्कः एतावत्तु उक्तवान्, सः ग्रहस्थितिं दृष्ट्वा केनचित् लिङ्गेन अवश्यम् अयं क्वचित् जीवति इति। तर्हि अत्र गणितागमस्तु अत्र वर्तते, परन्तु साक्षात् गणितागमः अत्र न प्रमाणम्, किन्तु गणितागमोत्तरम् अनुमानप्रमाणमपि अत्र प्रवर्तते। यतोहि ज्योतिषे कथं भवति, एतादृशग्रहस्थितिः भवति चेत् अयम् अवश्यं जीवति। इदानीं देवदत्तस्य जातकेपि एतादृशी ग्रहस्थितिः वर्तते, ग्रहस्थितिमिति स्वीकुर्मः, तर्हि एतादृशग्रहस्थितिः वर्तते। तर्हि एतादृशग्रहस्थितिबोधकजातकवत्वात् अयं देवदत्तोऽपि अवश्यं जीवति, शतायुः भवति, जीवति इति अनुमीयते। तर्हि गणितागमोऽपि वर्तते, तादृशगणितागमेन लब्धं लिङ्गं कृत्वा अनुमानप्रमाणमपि तत्र प्रवर्तते। तेन इदानीम् इदम् अवगतमस्ति, देवदत्तः क्वचित् जीवति, देशे वा बहिर्वा क्वचित् देवदत्तः जीवति। इदं ज्ञानं साधारणप्रमाणम् इति वक्तुं शक्यते। मया यथा पूर्वमुक्तं ज्ञानमपि प्रमाणशब्देन वक्तुं शक्यते, प्रमा अपि इदानीं प्रमाणशब्देन वक्तुं शक्यते। तर्हि इदम् एकं साधारणप्रमाणम्। इदानीम् अस्मिन्नेव स्थले असाधारणप्रमाणं किं भवति इति चेत्, एतादृशं देवदत्तं द्रष्टुकामः सः देवदत्तस्य गृहम् आगतः, सः किं तत्र चक्षुरिन्द्रियस्य व्यापारं कृतवान्, सः अवगतवान् इदानीम् अत्र गृहे देवदत्तः नास्ति, न दृश्यते इति सः अवगतवान्। तर्हि इदमेव इदानीम् अत्र असाधारणप्रमाणं भवति। देवदत्तः गृहे नास्ति इति यत् ज्ञानम् इदम् असाधारणप्रमाणं भवति। तर्हि एकं तु साधारणप्रमाणम्, अपरं तु असाधारणप्रमाणम्। यतोहि देशविशेषे अस्य देवदत्तस्य अभावम् अयम् इदानीं गृह्णाति, तर्हि इदम् असाधारणप्रमाणम्। इदानीं द्वे प्रमाणे एवम् अत्र वर्तेते, अनयोश्च विरोधोऽप्यस्ति। यतोहि गणितागममूल अनुमानेन गृहे वा बहिर्वा अस्ति इति अवगतं, गृहे च नास्ति इति इदानीम् अवगतं। तर्हि इदानीम् अनयोः ज्ञानयोः गृह अंशे अस्ति इदानीं विरोधः। तर्हि यतोहि गणितागममूल अनुमानेन किं लब्धं, देवदत्तः गृहे वा जीवति बहिर्वा जीवति इति अवगतं, देवदत्तश्च गृहे नास्ति इति च इदानीम् अवगतं। तर्हि गृहांशे, गृहे सत्त्वांशे इदानीं विरोधस्तु वर्तते। अतः अनयोः साधारण असाधारण प्रमाणयोः अस्ति प्रकृते विरोधः। इदानीम् अयं विरोधः परिहर्तव्यः। तर्हि अयं विरोधः कदा परिहृतो भवति, यदि अयं देवदत्तः बहिरस्ति चेत्। तर्हि इदानीम् अयं यः अविरुद्धांशः, बहिरस्तित्वरूपः अविरुद्धांशः यः कल्प्यते, अयम् अंशः उपपादकः भवति। कुतः, विरोधः अस्य अंशस्य प्रमायां सत्यां यः अवगतः विरोधः, सः विरोधः उपशान्तो भवति। नैव इदानीं विरोधोऽस्ति, यतोहि सः बहिरस्ति इति। अतः अयं यः बहिरस्ति, देवदत्तः बहिरस्ति इति यः अविरुद्धांशः, अयम् अविरुद्धांशः अवगतस्य विरोधस्य उपशामकः भवति इति कृत्वा, तादृश बहिरस्तित्वविषयिणी या प्रमा, सा प्रमा एव इदानीम् अर्थापत्तिप्रमा। नूतनः अंशः यः अवगतः, तद् बहिरस्तित्वरूपः अंशः, तद्विषयकम् इदं ज्ञानं, सा अर्थापत्तिप्रमा। अयमेव उपपादकरूपः अंशः अविरुद्धशब्देन उच्यते। विरोधपरिहारार्थं कल्प्यमानः अंशः, बहिरस्तित्वरूपः अंशः, सः इदानीम् अविरुद्धांशः इति शब्देनापि शास्त्रे व्यवह्रियते, अथवा उपपादकम् इति शब्देनापि इदं व्यवह्रियते। तर्हि इदानीं श्लोकस्य अर्थोऽपि प्रायेण स्पष्टीकृतो भवति। साधारणप्रमाणानां
असाधारणमानतः विरोधात्। तर्हि प्रकृते साधारणप्रमाणमस्ति, गणितागममूल अनुमानप्रमाणम् अथवा तज्जन्यं ज्ञानं वा प्रमाणशब्देन स्वीक्रियताम्। तस्य असाधारणमानतः विरोधात्। असाधारणमानतः विरोधोऽस्ति। किम् असाधारणं मानं? देवदत्तः इदानीं गृहे नास्ति इति असाधारणप्रमाणम् इति ज्ञानं तज्जनकम् अनुपलब्धिप्रमाणम् इति वा तद्वारा तत्रापि व्यवहर्तुं शक्यते। देवदत्तः गृहे नास्ति इति असाधारणप्रमाणम् अनयोः विरोधात्। तर्हि इदानीम् अत्र पञ्चम्यन्तं वर्तते, तेन पुनः अत्र करणत्वं विरोधस्य प्रमाणद्वयविरोधरूपस्य करणत्वंशस्य करणत्वं ज्ञापितं। तादृशविरोधरूपकरणात् किं भवति? अविरुद्धांशे धीः, विषयसप्तमी, अविरुद्धांशे धीः, अविरुद्धांश विषयक धीः ज्ञानं प्रमा, स एव अर्थापत्तिः इष्यते, अर्थापत्ति ज्ञानं भवति। तत्र च उदाहरणम् उच्यते। यथा जीवनमानस्य गृहाभाव प्रमाणतः विरोधात्। प्रकृते जीवनमानम् अस्ति, जीवनम् अवगतं गणितागममूलेन अनुमानेन। देवदत्तः गृहे वा बहिर्वा क्वचित् जीवति इति अवगतम्। अस्य ज्ञानस्य गृहाभाव प्रमाणतः, गृहे अभावं बोधयति यत् प्रमाणं, गृहस्य अभावः इति नास्ति, गृहे देवदत्तस्य अभावः इदानीं ज्ञायते। तादृशज्ञानेन इदानीं किं भवति? विरोधो भवति। विरोधात् करणीभूतात्, कारणीभूतात् इत्यपि पाठः अस्ति, करणीभूतात् इत्यपि पाठः अस्ति। करणीभूतात् इति पाठः साधुरिति भाति। करणीभूतात् किं कल्प्यते? बहिर्भावस्य कल्पनं, बहिर्भावः कल्प्यते, कल्पनम् इत्यस्य प्रमा इत्यर्थः, ज्ञानम् इत्येव अर्थः। तर्हि बहिर्भाव विषयक ज्ञानम् स अर्थापत्ति प्रमा इति आशयः। तथा च एतावता सामान्य इदम् अवगतम्। अर्थापत्ति प्रमाणं नाम प्रमाणद्वय विरोधः। तत्र एकं प्रमाणं साधारणप्रमाणं भवेत्, अपरञ्च असाधारणप्रमाणं भवेत्। अनयोः विरोधे सति एतात् अनयोः विरोध उपशामकं यत् तद्विषयकज्ञानं सा च अर्थापत्तिप्रमा भवति। अस्यैव आचार्यैरेव तद्व्याख्यायते। गणितागममूलेन अनुमानेन देवदत्तः गृहे बहिर्वा क्वचित् जीवति इति साधारण्येन अवगम्यते। साधारण्येन अवगम्यते। देशविशेषः कः इति न ज्ञायते, परन्तु अवश्यम् अयं देशविशेषे अस्ति इति अवश्यं भवेत्, अवश्यं ज्ञातव्यं भवति, अवश्यं ज्ञायते इति वक्तव्यं। तद् अग्रे अहं तदपि स्पष्टीकरिष्यामि। अस्तु, तथापि अवश्यं यदि गणितागमं ज्योतिषप्रमाणेन लिङ्गं कृत्वा अनुमानप्रमाणेन यदा अनुमीयते तदानीं जीवनमात्रं न अनुमीयते, किन्तु देशविशेषोऽपि अवश्यम् अनुमीयते इति वक्तव्यमेव इति तदग्रे स्पष्टीक्रियते। तथा च देवदत्तः गृहे बहिर्वा, परन्तु सः देशविशेषः कः इति तु इदानीं न निर्धार्यते। तर्हि अनिर्धारितदेशविशेषेण सहैव जीवनप्रमितिः भवति। तस्मादिदं साधारण्येन अवगम्यते इति निर्देशः क्रियते आचार्यैः। तस्य च गृहे नास्ति इत्यनेन विरोधे। तर्हि देवदत्तः गृहे बहिर्वा क्वचित् जीवति इति यत् ज्ञानं, तस्य ज्ञानस्य तच्छब्देन ज्ञानं स्वीकर्तुं शक्यते। तस्य ज्ञानस्य गृहे नास्ति इत्यनेन विरोधे, गृहे नास्ति इति यत् ज्ञानम् असाधारणप्रमाणरूपं ज्ञानं, तेन ज्ञानेन विरोधे सति अविरोधाय विरोधपरिहारार्थं बहिरस्ति इति कल्प्यते। कल्प्यते इत्यस्य प्रमीयते इत्यर्थः। तथा च इदं स्पष्टम्। तदिदं प्रमाणद्वयविरोधकरणकम् अर्थापत्तिज्ञानम् इति। तथा च इदमेव प्रमाणद्वयविरोधकरणकं, पश्यतु स्पष्टम् उक्तम्। प्रमाणद्वयविरोध एव करणं, प्रमाणद्वयविरोधः करणम्
यस्य तत् प्रमाणद्वय विरोधकरणकं कस्य अर्थापत्ति ज्ञानस्य। अस्तु, एतावत् पर्यन्तम् अर्थापत्ति प्रमा कीदृशी, तस्य प्रमाणं कीदृशम् इति एतावदुक्तम्। एतदुपरि इदानीं नैयायिकस्य पूर्वपक्षः अस्ति, तस्य पूर्वपक्षस्य निरासः इति ग्रन्थः अग्रे गच्छति। तथा च इदानीं नैयायिकपूर्वपक्षः अत्र अनूद्यते। अमुष्यास्त्वनुमानत्वम् इच्छन्तः तार्किकाः जगुः न मानयोर्विरोधोऽस्ति प्रसिद्धे चाप्यसौ समः। श्लोकः। नैयायिकानाम् आक्षेपः अत्र क्रियते। नैयायिकाः अत्र एवम् आक्षेपत्रयम् अत्र कुर्वन्ति। अंशत्रयम् अत्र मनसि स्थापनीयमस्ति। नैयायिकाः किं वदन्ति इति चेत् अर्थापत्तिप्रमाणस्य अनुमानप्रमाणे एव अन्तर्भावः इति तेषां मतम्। इत्युक्ते अर्थापत्तिप्रमाणेन यत्र यत्र प्रमा जायते इति मीमांसकाः यत्र व्यवहरन्ति तत्र अर्थापत्तिप्रमाणम् इति किञ्चित् प्रमाणं नास्ति, व्यवहारमात्रं तद्। वस्तुतः अनुमानप्रमाणमेव तत्र वर्तते, तथा च अनुमितिरेव तत्र जायते इत्येवम् अनुमानप्रमाणे तस्य अन्तर्भावः भवति इति एकम्। तर्हि अनन्तरं द्वितीयं किमस्ति तेषां, न मानयोर्विरोधोऽस्ति, प्रमाणद्वयविरोधः तैः नाङ्गीक्रियते इति अपरम्। प्रमाणद्वयविरोधः नास्ति कुत्रापि। इदानीं यत् प्रमाणद्वयविरोधः प्रमाणं भवति इति यदुक्तं तादृशं करणमेव निर्वक्तुं न शक्यते इति। किञ्च अनुमानप्रमाणस्य यदि अर्थापत्तिप्रमाणम् अङ्गीक्रियेत तर्हि अनुमानप्रमाणस्य उच्छेदः स्यात् इति तृतीयम्। तर्हि पश्यतु, अर्थापत्तिप्रमाणस्य अन्यस्य अङ्गीकारे अनुमानप्रमाणोच्छेदः इति एकः दोषः। अपरं तु किम् उच्यते इति चेत् अर्थापत्तिप्रमाणस्य वस्तुतः अनुमानप्रमाणे एव अन्तर्भावः इत्यपरः एकः आक्षेपः। प्रमाणद्वयविरोधश्च नैव सम्भवति इत्यपरः आक्षेपः। इति आक्षेपत्रयमस्ति इति मनसि स्थापयित्वा यदि ग्रन्थः अग्रे पठ्यते तर्हि सौलभ्यं स्यात्। इदानीम् अस्यां कारिकायां तु इदानीम् अंशद्वयमुक्तमस्ति। अमुष्यास्त्वनुमानम् इच्छन्तस्तार्किका जगुः। तार्किकाः किं कथयन्ति? अस्य अर्थापत्तिप्रमाणस्य अनुमानत्वम् इच्छन्ति। तर्हि अनेन किं ज्ञायते? अर्थापत्तिप्रमाणस्य अनुमानप्रमाणे एव अन्तर्भावः भवति इति तेषां मतं वर्तते। अयम् अंशः ज्ञायते। तर्हि एवम् इच्छन्तः ते किं कथयन्ति? न मानयोर्विरोधोऽस्ति प्रसिद्धे चाप्यसौ समः। न मानयोर्विरोधः अस्ति, प्रमाणयोः विरोधः नैव भवितुमर्हति। प्रमाणद्वयविरोधः नैव भवितुमर्हति। यत्र च भवद्भिः प्रदर्श्यते तत्र तु अनुमानप्रमाणमेव अस्ति। प्रसिद्धं स्थलं यत् भवता उच्यते, देवदत्तस्य बहिरस्तित्वकल्पनम् इति यत्र क्रियते तत्रापि अनुमानप्रमाणमेव प्रवर्तते इति। अस्तु, अनन्तरम् अनुमानप्रमाणस्य उच्छेदः इति तु अग्रे आगच्छति। इदानीं तस्य अथ प्रमाणयोः तावत् विरोधो न सम्भवति। इदं रजतं नेदं रजतम् इतिवत् एकस्य अप्रमाणत्वप्रसङ्गात् इति। पश्यतु, प्रमाणयोः विरोधः इत्येव असङ्गतम्। प्रमाणत्वेन अभ्युपगतयोः द्वयोः विरोधे सति अन्यतरस्य ज्ञानस्य अप्रामाण्यमेव स्यात् इत्येव लोके दृष्टमस्ति। यथा इदं रजतम् इत्येकं ज्ञानं जातं। पुरतस्तु शुक्तिः वर्तते, शुक्तिं दूरात् कश्चन दृष्टवान्, तस्य इदं रजतम् इति एकं ज्ञानं जातं। पश्चात् पार्श्वे आगतस्य तस्य नेदं रजतम् इति ज्ञानम् आगतम् इति स्थितिः। अस्याम् अवस्थायां
अत्र नेदं रजतम् इति ज्ञानेन इदं रजतम् इति ज्ञानस्य अप्रामाण्यं निश्चीयते इति अनुभवः अस्ति। तर्हि ज्ञानद्वयं तत्र च एकेन ज्ञानेन अपरं ज्ञानं बाध्यते। तर्हि अवश्यं बाध्यमानं ज्ञानं किं भवितुं नार्हति, प्रमा भवितुं नार्हति, प्रमाणं वा भवितुं नार्हति। प्रमाणम् इत्युक्ते प्रमा इत्येव अर्थः। तथा च यत्र द्वयोः ज्ञानयोः परस्परं विरोधः दृश्यते तत्र एकं बाधकं ज्ञानं प्रमा, बाध्यमानं ज्ञानं तु अप्रमा इत्येव लोके दृश्यते। तर्हि प्रमाण विरोधस्तु ज्ञानयोः विरोधस्तु सर्वदा अन्यतर ज्ञाननिष्ठ अप्रामाण्य प्रयोजकम् इति दृष्टमस्ति। यत्र ज्ञानयोर्विरोधोऽस्ति तत्र एकं ज्ञानम् अप्रमा इति अवश्यम् अङ्गीकर्तव्यं। यथा इदं रजतं नेदं रजतम् इति स्थले, अतः तत्रापि प्रमाणद्वयविरोधः इति तु नास्ति। अतः अस्मिन्नपि स्थले यस्मात् प्रमाणद्वयविरोधः इति कुत्रापि न प्रदर्शयितुं शक्यते, तस्मात् अत्रापि प्रमाणद्वयविरोधः इति तु न सम्भवति इति आक्षेपः। तर्हि प्रमाणयोः तावत् विरोधो न सम्भवति। कुतः? इदं रजतं नेदं रजतम् इतिवत् एकस्य अप्रमाणत्वप्रसङ्गात् एकं ज्ञानं तु अवश्यं यत्र ज्ञानयोः विरोधो दृश्यते तत्र सर्वत्रापि विरुध्यमानं ज्ञानम् अप्रमा इत्येव दृश्यते इति कृत्वा प्रकृतेऽपि एकस्य ज्ञानस्य अप्रमात्वमेव स्यात् यदि एवम् अङ्गीक्रियते तत्तु भवता नेष्यते। तर्हि प्रमाणद्वयविरोधः इति न सम्भवति। तदुपरि इदानीम् अत्र मीमांसकः पृच्छेत्, अस्तु तत्र तथा इदं रजतं नेदं रजतम् इति स्थले तथा अस्तु, तत्र प्रमाणयोः विरोधः इति मास्तु, परन्तु दृष्टे न हि दृष्टे अनुपपन्नं नाम प्रकृते तु अस्ति प्रमाणयोः विरोधः। देवदत्तः गृहे वा बहिर्वा क्वचित् जीवति इति ज्ञानस्य प्रमाणस्य, देवदत्तः गृहे नास्ति इति च प्रमाणस्य इदानीं विरोधः अस्ति एव। तर्हि कः दोषः, कः क्लेशः? अस्ति एव खलु विरोधः इति। ननु तथापि उक्तप्रमाणयोः विरोधो दृश्यते इति चेत् तत्र वदति तार्किकः तदप्याशामात्रं न तत्रापि अत्रापि विरोधः इति न वक्तुं शक्यते। कुतः? अत्र हि गृहे बहिर्वा इति सन्देहास्पदस्यैव देशविशेषस्य गृहाभावप्रमाणेन बाधो जातः। अत्र कयोर्विरोधः इति चेत् एकस्तु सन्देहः, अपरस्तु निश्चयात्मकम् अपरं ज्ञानम्, एकस्तु सन्देहो भवति। इति ज्ञानेन सन्देहस्य वा सन्दिग्धस्य वा बाधः, न तु द्वयोः प्रमाणयोः अत्र विरोधो भवति। न हि सन्देहः प्रमाणं। कथं पश्यतु, गृहे वा कथं सः पुरुषः आगतः अस्ति, सन्दिहानः आगतः सः। गृहे बहिर्वा देवदत्तः अस्ति इत्येवं सन्देहः तस्य पुरुषस्य आसीत्, तर्हि सन्देहेनैव सः इदानीम् अत्र आगतः अस्ति। तर्हि इदानीं तस्य सन्दिग्धस्य देशविशेषस्य गृहरूपस्य देशविशेषस्य इदानीं कथं सः गृहमेव आगतः, गृहे स्यात् इति मत्वा खलु सः आगतः अस्ति। गृहे अवश्यमस्ति इति तु तेन न ज्ञातं। देवदत्तः गृहे वा बहिर्वा क्वचिदस्ति इत्येतावदेव ज्ञातं। देशविशेषे गृहे सः अस्ति इति तु निश्चयं तु सः न प्राप्तवान् एतावता। तर्हि सः कथं गृहमेव आदौ आगतवान् देवदत्तं द्रष्टुम् इति पृष्टे सति अस्माभिर्वक्तव्यं। सन्देहादेव सः गृहम् आगतवान्। तर्हि सन्देहस्तु तस्य अवश्यं वर्तते। अस्य सन्देहस्य अथवा सन्दिग्धस्य देशविशेषस्यैव इदानीं प्रमाणेन बाधः। येन गृहाभाव प्रमाणेन, गृहे अभावबोधक प्रमाणेन इत्यर्थः, तेन बाधो जातः। तर्हि इदानीम् अत्र प्रमाणद्वयविरोधः इति अस्ति वा? नास्ति। सन्देहप्रमाणयोः एव विरोधः, न तु द्वयोः प्रमाणयोः विरोधः इति कृत्वा अत्र प्रमाणद्वयविरोधरूपार्थापत्तिप्रमाणं न वक्तुं शक्यते इति आशयः। तदानीम् इदानीं पुनः पृच्छेत् तदुपरि मीमांसकः, तत् कथं देवदत्तः गृहे वा बहिर्वा अस्ति,
गृहे वा बहिर्वा क्वचित् जीवति इति खलु इदानीम् अवगतमस्ति। तर्हि इदानीं देशविशेषोऽपि अवगत एव साधारणप्रमाणेन। तस्य च देशविशेषस्य इदानीम् असाधारणप्रमाणेन बाधः जातः खलु। तर्हि सन्दिहानः इति अस्तु नाम, परन्तु तदुत्तरं सः यदा गणितागममूलेन अनुमानेन यदा सः अनुमितिं प्राप्तवान् तदानीं तु देशविशेषोऽपि तेन अवगत एव, सन्दिहानस्तु पूर्वमासीत्। तर्हि देशविशेषोऽपि अवगतः, स तु अनिर्धारितविशेषः इति अस्तु नाम। तस्य च इदानीं गृहाभावप्रमाणेन बाधः जातः खलु इति तदुपरि पृष्टे सति वदति तार्किकः तथा न। एवं संगतिः वक्तव्या अग्रिमपङ्क्तेः। अग्रिमपङ्क्तिः का? जीवनप्रमाणेन हि जीवनमात्रं देशसामान्यसम्बन्धो वा विषयीकृतः न तदुभयमपि गृहाभावप्रमाणेन स्पृष्टम् आघ्रातं वा। तस्मात् जीवन गृहाभावप्रमाणयोः विरोधस्यैव अभावात् कथं तेन करणीभूतेन अर्थापत्तिरुच्यते इति। सः किं वदति? तथा न, जीवनप्रमाणेन देशविशेषः नैव अवगतः, किन्तु किम् अवगतं? जीवनमात्रं, जीवनम् अवगतं। सः जीवति इत्येव खलु अवगतं। तर्हि कः विरोधः? अथवा देशसामान्यसम्बन्धो वा अवगतः, सः केनचित् देशेन सह देवदत्तः सम्बद्धोऽस्ति इति एतावदेव अवगतं। तर्हि तस्यापि इदानीं बाधो नास्ति। देशसामान्यसम्बन्धः अवगतः न बाध्यते। इदानीमपि देशसामान्यसम्बन्धः तस्य भवितुमर्हति इत्येव ज्ञानं, तद्विरुद्धांशः कश्चन न गृहीतः अस्ति। तर्हि जीवनप्रमाणेन यद् अवगतं तेन अंशेन विरोधं कर्तुं न कोऽप्यंशः गृहाभावप्रमाणेन विषयीकृतः अस्ति। यदि जीवनप्रमाणेन अवगतस्य विषयस्य विरुद्धः कश्चन अर्थः यदि गृहाभावप्रमाणेन अवगतः स्यात् तदानीम् अनयोः प्रमाणयोः विरोधः स्यात्। तत्र विषयं दृष्ट्वा खलु विरोधः भवेत्। प्रकृते तु न तादृशः अर्थः गृहाभावप्रमाणेन अवगतः अस्ति। न तु तदुभयमपि गृहाभावप्रमाणेन स्पृष्टम् आघ्रातं वा। इत्युक्ते जीवनप्रमाणेन किम् अवगतं? जीवनमात्रं वा अवगतं, देशसामान्यसम्बन्धो वा अवगतः इति उच्यताम्। उभयथापि तदुभयमपि गृहाभावप्रमाणेन गृहे देवदत्तस्य अभावबोधकप्रमाणेन नैव स्पृष्टम्। स्पृष्टम् इत्युक्ते किञ्चित् समीपे स्थित्वा गृह्णामश्चेत् स्पृष्टम् इति उच्यते, दूरे चेत् किञ्चित् आघ्रातम् इति उच्यते। इदं तु अनेन प्रमाणेन तु इदं नैव स्पृष्टमस्ति न वा आघ्रातमस्ति इति आलङ्कारिकप्रयोगः। इत्युक्ते नैव विषयीकृतम् इत्यर्थः। न विषयीकृतम् इत्ययमर्थः अत्र लक्षणया उच्यते। न स्पृष्टं नैव आघ्रातं वा। जीवनप्रमाणेन गृहीतस्य अंशस्य विरुद्धांशः कश्चन अनेन प्रमाणेन नैव विषयीकृतः इति तात्पर्यार्थः। तस्मात् जीवन गृहाभावप्रमाणयोः विरोधस्यैव अभावात्। तर्हि जीवनप्रमाणं गृहे अभावबोधकं च यत् प्रमाणम् अनयोः विरोध एव नास्ति इत्यस्यां स्थितौ प्रमाणद्वय विरोधरूप अर्थापत्ति प्रमाणमेव नास्ति इति करणमेव भवता वक्तुं न शक्यते। तर्हि तादृशकरणभूतेन अर्थापत्तिज्ञानम् उपपादकविषयकप्रमा अतिरिक्ता जायते इत्यादिकं कथं भवान् निरूपयति इति नैयायिकस्य प्रश्नः। अपि च ईदृशस्य विरोधस्य प्रसिद्धानुमितिष्वपि संभवात् अनुमाजालम् अर्थापत्तिः ग्रसिष्यते। मया उक्तम् अंशत्रयमस्ति इति तत्र तृतीयः अंशः किम्? अनुमानप्रमाणोच्छेदः। तदेव इदानीम् अनेन श्लोकेन शङ्क्यते। अनुमानप्रमाणमेव इदानीम् उच्छिद्येत इति। कथं? ईदृशस्य विरोधस्य नाम एतावत्पर्यन्तम् उक्तः यः विरोधः। कः विरोधः उक्तः? साधारणप्रमाणस्य असाधारणप्रमाणस्य च यः विरोधः, अर्थापत्तिप्रमाणरूपः यः विरोधः, अस्य प्रमाणस्य प्रसिद्धानुमितिष्वपि संभवात्। प्रसिद्धानुमितिर्नाम
पर्वतो वह्निमान् धूमात् महानसवत् इत्याद्यनुमानप्रयोगेण जायमानाया पर्वतो वह्निमान् इत्याकारकानुमितयः तादृशस्थलेष्वपि सम्भवात् अर्थापत्तिप्रमाणं तत्रापि प्रवर्तितुमर्हति इति अनुमाजालम् अनुमाजालं नाम अनुमानप्रमाणसामान्यम् अर्थापत्तिः ग्रसिष्यते नाम स्वस्मिन्नेव अन्तर्भावयति अर्थापत्तिप्रमाणम् अनुमानप्रमाणसामान्यं स्वस्मिन्नेव अन्तर्भावयेत् कथम् उच्यते पश्यतु यत्र धूमः तत्र अग्निः इति व्याप्तिग्राहकप्रमाणेन हि पर्वतेऽपि अग्निः प्राप्तः पर्वते अग्निः अवगतः अस्ति कथम् अवगतः अस्ति व्याप्तिग्राहकप्रमाणेन यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिरवगता अस्ति तर्हि तद्वशादेव अस्माभिः किम् अवगतं पर्वते वह्निरस्ति इति अस्माभिरवगतम् अथवा धूमो वा दृश्यमानः पर्वते स्वकारणम् अग्निम् आक्षिपति व्याप्तिग्राहकं प्रमाणं तिष्ठतु अथवा धूमः दृश्यते पर्वते तर्हि दृश्यमानः धूमः किं करोति स च धूमः स्वस्य कारणं विना स्वस्य धूमस्य कारणमस्ति वह्निः तर्हि वह्निरूपं कारणं विना तत् सः धूमः पर्वते स्थातुं नार्हति इति कृत्वा सः धूमः अग्निम् आक्षिपेत् अग्निमाक्षिपति तर्हि किं भवति व्याप्तिग्राहकप्रमाणेन धूमदर्शनेन वा पर्वते क्वचित् अग्निरस्ति इति अवगतम् इति वदन्ति इत्युक्ते साधारणप्रमाणम् अत्र प्रदर्श्यते किं व्याप्तिग्राहकप्रमाणं वा भवतु धूमदर्शनं धूमज्ञानं वा भवतु पर्वतो धूमवान् इति ज्ञानं वा भवतु तेन किं ज्ञातं भवति पर्वते क्वचित् अग्निः अस्ति इदं ज्ञानमेव साधारणप्रमाणम् कुत्रचित् पर्वते वह्निरस्ति इत्युक्ते पर्वते कुत्रचित् पर्वते एव कस्मिंश्चित् देशे वह्निरस्ति इति अवगतम् इदानीम् अस्य साधारणप्रमाणस्य असाधारणप्रमाणेन सह विरोधोऽपि प्रकृते अस्ति इत्येतत् प्रदर्श्यते तस्य च ऊर्ध्वदेशे अनुपलम्भः इदानीं पर्वतस्य ऊर्ध्वदेशः चक्षुषा सह सन्निकृष्टः अस्ति तत्र च इदानीं वह्निर्न दृश्यते तर्हि पर्वते ऊर्ध्वदेशे न वह्निः इति ज्ञानम् इदानीं जायते इदं तु असाधारणप्रमाणम् यतोहि स्थलविशेषे इदानीं वह्नेः अभावम् इदानीं गृह्णाति तर्हि इदं तु असाधारणप्रमाणम् तर्हि इदानीम् अस्य साधारणप्रमाणस्य पर्वते क्वचित् वह्निरस्ति इति यत् साधारणप्रमाणम् अस्य साधारणप्रमाणस्य पर्वते ऊर्ध्वदेशे वह्निर्नास्ति इति असाधारणप्रमाणस्य च अस्ति विरोधः तर्हि साधारणप्रमाणस्य असाधारणप्रमाणस्य च विरोधः इति यत् अर्थापत्तिप्रमाणं वर्तते तदत्र वर्तते तर्हि तस्य च ऊर्ध्वदेशे अनुपलम्भेन विरोधात् किं कल्प्यते अधोदेशे वह्निः कल्प्यते प्रमीयते इति अर्थापत्तितापत्तिः इति अत्र पर्वतो वह्निमान् इति ज्ञानस्य अर्थापत्तित्वम् एव आपद्येत न तु अनुमितित्वम् तथा च अर्थापत्तिप्रमा एव अत्र अस्ति अर्थापत्तिप्रमाणात् इयं जायते अनुमानप्रमाणं मास्तु सर्वत्र एवमेव अन्यत्रापि यत्र यत्र अनुमितिः जायते इति उच्यते सर्वत्रापि अर्थापत्तिप्रमाणमेव अस्तु तस्मात् इयम् अनुमानपक्षे प्रक्षेप्तव्या अनुमानपक्षे इयं प्रक्षेप्तव्या अनुमानप्रमाणे अर्थापत्तिप्रमाणस्य अन्तर्भावः कर्तव्यः किम् अन्ततो गत्वा अनुमानपक्षे अस्य तस्मात् किं तर्हि निगमनमिदं तर्हि यदि अर्थापत्तिप्रमाणम् अङ्गीक्रियेत तर्हि अनुमानप्रमाणस्य उच्छेदः स्यात् तस्मात् किं कर्तव्यम् अर्थापत्तिप्रमाणं नैव अङ्गीकर्तव्यं तथा निगमनं कर्तव्यं यतोहि त्वमपि अनुमानप्रमाणम् इच्छसि अनुमानप्रमाणं सर्वैः तार्किकेणापि स्वीकर्तव्यं भाट्टेनापि स्वीकर्तव्यं तर्हि अनुमान पश्यतु यदा कश्चन वादी अन्यं वादिनं प्रति आक्षेपं करोति आक्षिप्यमाणम् अनिष्टं स्यात् इति अस्ति नियमः
प्रकृते इदम् अनिष्टम्, इष्टापत्तिः न वक्तुं शक्यते, तादृशमेव अनिष्टं दातव्यम्। इदानीं तार्किकः अत्र आपादनं करोति अनुमानप्रमाणस्य उच्छेदः स्यात्, तदानीं भाटः वक्तुं न शक्नोति इष्टापत्तिः, यतोहि इदम् अनिष्टं तस्य, सः अनुमानप्रमाणम् इच्छति। अतः अनुमानप्रमाणोच्छेदः स्यात् इति आक्षेपे क्रियमाणे इष्टापत्तिस्तु त्वया वक्तुं न शक्यते। तर्हि तादृशम् अनिष्टं वारयितुं त्वयापि किं कर्तव्यम्? अर्थापत्तिप्रमाणं नाङ्गीकर्तव्यम्। तथा च अनुमानपक्षे प्रक्षेप्तव्या इति। किञ्च इत्थञ्च अनुमीयते तावन्मात्रं न, इदानीं यत्र अर्थापत्तिप्रमाणं प्रवर्तते इति यत् स्थलं त्वया प्रदर्शितं तत्र अनुमानप्रमाणेनैव तादृशं ज्ञानं भवितुमर्हति इति कृत्वा अतिरिक्तम् अर्थापत्तिप्रमाणं नाङ्गीकर्तव्यम् इत्यपि इदानीं वदति तार्किकः। कथं? देवदत्तः बहिरस्ति, जीवित्वे सति गृहे असत्वात्, यः जीवन् यत्र नास्ति सः ततः अन्यत्रास्ति, यथा अहम् इति अनुमानप्रयोगः। अनेन अनुमानप्रयोगेण अनेन अनुमानप्रमाणेन बहिरस्तित्वं ज्ञायते। तर्हि अर्थापत्तिप्रमाणम् अन्यत् नापेक्षितम् इति आशयः। अस्तु, कः अर्थः अस्य? देवदत्तः इति पक्षः। इदानीम् इदं स्थलं कश्चन गणितागममूलेन अनुमानप्रमाणेन देवदत्तः कुत्रचित् गृहे वा बहिर्वा क्वचित् जीवति इति अवगत्य देवदत्तं द्रष्टुकामः देवदत्तस्य गृहम् आगतः। इदानीं देवदत्तगृहस्य अन्तः स्थित्वा स च इदानीं तत्र पश्यति, सर्वत्र प्रकोष्ठे देवदत्तं न पश्यति। तस्याम् अवस्थायां सः इदानीम् अनुमानप्रयोगं करोति इति चिन्तयतु। तस्याम् अवस्थायां कीदृशम् अनुमानप्रयोगं सः करोति? देवदत्तः बहिरस्ति, देवदत्तः इति पक्षः बहिरस्तित्वं साध्यते, हेतुः अस्ति जीवित्वे सति गृहे असत्वं। गृहे असत्वं गृहासत्वम् इति वदामः सौकर्यार्थं, गृहासत्वं। तर्हि जीवित्वे सति गृहासत्वम् इति विशिष्टः हेतुः। व्यतिरेकव्याप्तिः अत्र वर्तते। यः जीवन् इत्युक्ते अथवा यः जीवन् यत्र नास्ति सः ततः अन्यत्र अस्ति, यथा अहम्, एवं व्यतिरेकव्याप्तिरेव। व्यतिरेकदृष्टान्तः अस्ति, व्यतिरेकव्याप्तिश्च अत्र वर्तते। यो जीवन् यत्र नास्ति सः ततोऽन्यत्र अस्ति, यथा अहम् इति दृष्टान्तः। अत्र इदानीं पश्यतु, अत्र आदौ दृष्टान्ते हेतु व्याप्तेः समन्वयं कुर्मः। तर्हि अत्र व्यतिरेकदृष्टान्तः इति कृत्वा साध्याभावः हेत्वभावश्च दृष्टान्ते वक्तव्यः अस्ति। इदानीं पश्यतु, अहं नाम इदानीं देवदत्तं दृष्टुकामः देवदत्तस्य गृहस्य अन्तः तिष्ठन् अयम् इदानीं बहिर्नास्ति। अयं तु देवदत्तगृहे खलु अयं वर्तते। तर्हि अयं न बहिरस्ति। तर्हि बहिरस्तित्वरूपं यत् साध्यं तत् दृष्टान्ते नास्ति। तर्हि बहिरस्तित्वाभावः साध्याभावः अत्र दृष्टान्ते वर्तते। इदानीं हेतोः अभावः अपि वर्तते। यतोहि हेतुः विशिष्टः, जीवित्वे सति गृहासत्वम्। यद्यपि दृष्टान्ते अहं पदार्थे जीवित्वम् अस्ति, तथापि गृहासत्वं नास्ति। गृहसत्वमेव वर्तते। अयं गृहे तिष्ठति, गृहस्य अन्तः तिष्ठति। तर्हि विशेषणम् अस्ति चेदपि विशेष्यं नास्ति इति कृत्वा विशेष्याभावप्रयुक्तविशिष्टाभावः अत्र लभ्यते। तथा च हेतोः अभावः अपि अहं पदार्थे लभ्यते। तथा च बहिरस्तित्वरूपसाध्यस्य अभावः जीवित्वविशिष्टगृहासत्वरूपहेतोश्च अभावः लभ्यते इति कृत्वा अत्र व्याप्तेः समन्वयस्तु भवति। व्याप्तिज्ञानं व्यतिरेकव्याप्तिज्ञानम् अहं पदार्थे भवति, अहं पदार्थान्तर्भावेण भवति। इदानीम् अत्र हेतौ अस्ति दलद्वयं। जीवित्वम् इति एकं विशेषणं, गृहासत्वम् इति विशेष्यं दलम्। इदानीम् अत्र जीवित्वम् इति विशेषणं न दीयते चेत् देवदत्तः बहिरस्ति गृहासत्वात् इत्येव यदि अनुमानप्रयोगः स्यात्, गृहासत्वमात्रं यदि हेतुः स्यात्,
तर्हि मृते व्यभिचारः भवति। यः मृतः सः बहिरपि नास्ति, मृतस्तु न कुत्रापि वर्तते, तर्हि बहिरपि नास्ति सः, तर्हि बहिरस्ति। व्यभिचारो नाम साध्याभाववद् वृत्तित्वं हेतोः अथवा साध्याभाववद् वृत्तिः हेतुः व्यभिचारः। तर्हि इदानीम् अयं मृतः न बहिरस्ति, तर्हि बहिरस्तित्वरूपं यत् साध्यं तदभावः मृते वर्तते, परन्तु गृहासत्वरूपः हेतुः तत्र वर्तते। यतोहि गृहेऽपि नास्ति खलु मृतः, मृतः कुत्रापि नास्ति, बहिरपि नास्ति, गृहस्य अन्तः अपि नास्ति। तर्हि इदानीं गृहासत्वं तादृशः मृतः स्वीकर्तव्यः, तस्य सत्वं तु नास्ति, तस्य जीवी सः न वर्तते इदानीं तादृशः मृतः। तर्हि गृहासत्वम् अपि तत्र वर्तते इति कृत्वा तत्र व्यभिचारः स्यात्। अतः किं दलं निवेशनीयं, जीवित्वम् इति विशेषणं दातव्यम्। इदानीं गृहासत्वरूपविशेष्यं मृते वर्तते चेदपि जीवित्वरूपं विशेषणं तु नास्ति, यतोहि सः न जीवति। जीवित्वं नाम प्राणधारण, प्राणधारणकर्तृत्वं, प्राणधारणाश्रयत्वं खलु, तर्हि तत्तु नास्ति। प्राणधारणकर्ता न भवति अयं यः मृतः, तर्हि प्राणधारणकर्तृत्वरूपं जीवित्वं तस्य नास्ति इति कृत्वा साध्याभाववति मृते हेतुरपि नास्ति इति कृत्वा न व्यभिचारः। तस्मात् जीवित्वम् इति दातव्यमेव। अस्तु, जीवित्वमात्रम् उच्यतां तर्हि देवदत्तः बहिरस्ति जीवित्वात् इत्येतावदेव अस्तु इति चेत्, तथा चेत् गृहस्य अन्तः विद्यमानः यः पुरुषः तत्र व्यभिचारो भवति। यदि वा अस्मिन्नेव पुरुषे व्यभिचारः अथवा देवदत्तस्य कश्चन बान्धवः गृहस्य अन्तः वर्तते इति चिन्त्यताम्, अथवा तस्य पत्नी तत्र वर्तते इति चिन्त्यताम्, तत्र इदानीं बहिरस्तित्वम् इति साध्यं नास्ति। तस्मिन्नेव गृहे वर्तमानः कश्चन स्वीक्रियताम्, यतोहि एतद्गृह बहिरस्तित्वम् एव खलु अत्र साध्यते। तर्हि तस्मिन्नेव गृहे देवदत्तस्य पत्नी या वर्तते, तस्यां पत्नौ अथवा देवदत्तस्य बान्धवः यः वर्तते, तत्र किं नास्ति, बहिरस्तित्वम् इति साध्यं नास्ति, परन्तु तत्र जीवित्वं वर्तते। अतः बहिरस्तित्वाभाववति देवदत्तगृह अन्तर्वर्तिनि बान्धवे पत्नौ वा जीवित्वरूपः हेतुः वर्तते इति कृत्वा तत्र व्यभिचारो भवति। तस्मात् विशेष्यदलम् अपि निवेशनीयं। विशेष्यं दलं वर्तते गृहासत्वम्। इदानीं तु व्यभिचारो नास्ति, यतोहि तत्र देवदत्तपत्न्यां वा अथवा तस्य बान्धवे वा गृहसत्वमेव वर्तते, न तु गृहासत्वं। जीवित्वम् इति विशेषणम् अस्ति चेदपि गृहासत्वरूपं विशेष्यं तत्र नास्ति इति कृत्वा विशिष्टस्य हेतोः अभावः तत्र लभ्यते इति साध्याभाववति तत्र हेतुरपि नास्ति इति कृत्वा न व्यभिचारः। अतः दलद्वयघटितः अयं हेतुः उपपन्नः, दलद्वयमपि अपेक्षितमेव। व्यतिरेकव्याप्तिश्च अत्र वर्तते, अहं पदार्थे गृह्यते। एवं चेत् प्रकृते पक्षः यः अस्ति देवदत्तः, तत्र अयं हेतुः वर्तते। जीवित्वम् इति प्रथमं विशेषणम् अस्ति, यतोहि तत् साधारणप्रमाणेन अवगतं। गृहासत्वम् इदानीं साधारणप्रमाणम् असाधारणप्रमाणम् इति विभागो मास्तु। इदानीं नैयायिकः खलु वदति जीवित्वम् अपि इदानीं कथञ्चित् अवगतं, गृहासत्वम् अपि इदानीम् अवगतं। तर्हि जीवित्वे सति गृहासत्वम् इति यः हेतुः, सः हेतुः प्रकृते पक्षे वर्तते। तर्हि व्याप्तिज्ञानबलात् अयं हेतुः यदा पक्षे सिद्ध्यति, तर्हि व्याप्तिज्ञानबलात् अवश्यं साध्यमपि सिद्ध्यति, तथा च बहिरस्तित्वम् अत्र अनुमातुं शक्यते। तथा च देवदत्तः बहिरस्ति जीवित्वे सति गृहासत्वात्। यः जीवन् यत्र नास्ति सः ततः अन्यत्र अस्ति। यथा अहं जीवन्नेव अस्मि, अहं यत्र नास्मि, गृहात् बहिः अहं नास्मि, तर्हि ततः अन्यत्र, बहिर्देशात् अन्यत्र अस्मिन् गृहे अहम् अस्मि इति व्यतिरेकदृष्टान्ते व्याप्तिः गृह्यते। अतः वञ्चितमेतत् पञ्चमप्रमाणम् इति। अतः अर्थापत्तिप्रमाणम् इति किञ्चित् पञ्चमं प्रमाणम् अस्ति इति मीमांसकैः यदुक्तं तद् वञ्चनामात्रं, वस्तुतः एतादृशम् अर्थापत्तिप्रमाणम् इति नास्ति इति मीमांसकैः वञ्चना एव कृता। एतादृशं पञ्चमप्रमाणं नास्त्येव, अनुमानप्रमाणमेव अस्ति इति एतावत् जातम्।
इतः परं तु अस्य निरासः अस्ति। एतावत् इदानीम् अंशत्रयम् उक्तम्। अनुमानप्रमाणस्य उच्छेदः एव स्यात्, प्रमाणद्वयविरोध एव न सम्भवति इत्यपि उक्तम्। प्रमाणद्वयविरोधो न सम्भवति, अनन्तरं किम् अनुमानप्रमाणे अन्तर्भावः अपि कर्तुं शक्यते, अतः इदं पृथक् नापेक्षितम् इत्यपि उक्तम्। तर्हि एतेषाम् अंशानां खण्डनम् अग्रे क्रियते। श्वः द्रष्टुं शक्यते इति भाति। समयः जातः, इतः परं प्रश्नान् कर्तुं समयः दातव्यः इति अत्र स्थापयामि। प्रश्नाः सन्ति चेत् पृच्छामः। आचार्यः, तत्र जीवनं नाम प्राणधारणं भवति। गणितादिशास्त्रेण तु प्राणधारणं गृहीतं भवति। अनुपलब्धिप्रमाणेन अथवा प्रत्यक्षेण वा अभावः नाम पुरुषस्य अभावः गृहीतो भवति, प्राणधारणाभावः न गृहीतः। तस्मात् प्रमायो नाम प्रमाणयोः विरोधः नास्ति किल इति। तस्मिन् अवगतम्। तस्मिन् अंशे तु नास्ति विरोधः। जीवनप्रमाणेन तु प्राणधारणं गृहीतं, प्राणधारणाभावस्तु न अनेन अनुपलब्धिप्रमाणेन गृहीतः, किन्तु गृहासत्वमात्रं। तर्हि तदंशमादाय नास्त्येव विरोधः। तर्हि कस्मिन् अंशे इत्येतत् द्रष्टव्यमस्ति। अत्र इदं वस्तुतः श्वः वक्तुं शक्यते स्म, परन्तु इदानीम् अद्यैव वक्तुं शक्यते। अत्र कस्मिन् अंशे विरोधः इति चेत् देशविशेषः इत्यस्मिन् अंशे अत्र विरोधो भवति। अत्र पश्यतु, अत्र कथं भवति। गणितागमेन किम् अवगतम् इति चेत् सः जीवति इति अवगतम्। जीवनमात्रम् आगमप्रमाणेन अवगतम्। परन्तु तदुत्तरं यदा अनुमीयते, पश्यतु मया किम् उक्तं, साधारणप्रमाणं गणितागममूलम् अनुमानप्रमाणम् इति उक्तं खलु। तर्हि गणितागममात्रं न, तत्र तदुत्तरम् अनुमानप्रमाणमपि वर्तते। तर्हि ग्रहस्थितिं दृष्ट्वा जीवनम् अनुमितं, तच्च जीवनं यद् अनुमितमस्ति यदा अनुमानकाले अस्माभिः तत्र जीवित्वमात्रं न अत्र अनुमातुं शक्यते। गणितागमलिङ्गेन अनुमितिः यदा भवति तदानीं जीवनमात्रं न अनुमितौ विषयः, किन्तु देशविशेषः अपि विषयः भवति। कथं? धर्मिग्राहकमानेन। पश्यतु, धर्मिग्राहकमानेन तत्र देशविशेषसम्बन्धोऽप्यवगम्यते। कथम् इति चेत् पश्यतु, तर्कसहकृतः यदा परामर्शो भवति तदानीं परामर्शः कञ्चित् अतिरिक्तमप्यंशं तत्र भासयति। यथा उच्यते खलु, तत्र इदानीं ईश्वरस्य ज्ञानं यदा अनुमानप्रमाणेन साध्यते तदानीम्, अथवा ईश्वरो वा यदा साध्यते तदानीं सिद्ध्यतो धर्मस्य नित्यत्वे एकत्वे च लाघवम् इति तर्कसहकृतपरामर्शजन्य अनुमितौ भासमानः ईश्वरो वा तत् ज्ञानं वा तद् नित्यम् एकञ्च सिद्ध्यति इति नित्यत्वम् एकत्वं च अनुमितौ विषयः इति उच्यते। परन्तु नित्यत्वम् एकत्वम् इति अनयोः अंशयोः व्याप्त्या सह कोऽपि सम्बन्धो नास्ति प्रकृते परामर्शे। परन्तु किं भवति, तद् सः परामर्शः यदा तर्कसहकृतो भवति तदानीं तस्याम् अनुमितौ नित्यत्वम् एकत्वम् इत्यादिकं तत्र भासते। इदमेव तरः धर्मिग्राहकमानेन तयोः सिद्धिः इति भवति इति उच्यते। तर्हि एवमेव पश्यतु, अत्रापि कश्चन तर्कः वक्तुं शक्यते। इदानीं वयं पश्यामः कथम् अनुमानप्रयोगः अत्र स्यात्। पश्यतु, देवदत्तः शतायुष्टज्ञापकग्रहस्थिति घटितजातकवत्वात् इति वा कश्चन हेतुः इति उच्यताम्। कथञ्चित् पक्षधर्मता अनेया अस्ति। तर्हि यदा अयम् अनुमानप्रयोगः क्रियते, अस्माच्च यदा परामर्शो जायते, अस्य परामर्शस्यापि अस्ति तर्कसहकृतत्वम्। कीदृशः तर्कः? यो यः जीवति सः किञ्चित् देशवर्ती, किञ्चित् देशविशेषवृत्तिः सः, अथवा किञ्चित् देशावच्छिन्नः इति प्राणधारणं यो यः करोति तस्य सर्वस्यापि देशविशेषवर्तित्वं, देशविशेषवृत्तित्वम् अथवा देशविशेषसम्बन्धोऽपि अवगत एव। कथं? धर्मिग्राहकमानेन। तर्हि तादृशदेशविशेषम् अनवगत्य तत्र जीवनं नैव अवगम्यते इति स्थितिः। यदि अयं तर्कः तत्र परामर्शः सहकारं करोति इति कृत्वा,
तर्हि अवश्यं देशविशेषसम्बन्धः अवगतः। इदानीम् अत्र किम् अवगतम् अस्माभिः? देशविशेषे गृहे अयं नास्ति इति च अवगम्यते। तर्हि अन्यश्च देशविशेषः नैव अवगतः एतावत्पर्यन्तम्। तर्हि देशविशेषः गणितागममूल अनुमानप्रमाणेन लब्धं, कथं धर्मिग्राहकमानेन, यतोहि तर्कसहकृतपरामर्शः अस्ति इति कृत्वा इदानीं देशविशेषे गृहे अयं च नास्ति इति अनुपलब्धिप्रमाणेन अवगतं। अन्यः देशविशेषश्च न गृहीतः इत्यस्याम् अवस्थायां विरोधोऽस्ति। इयमेव प्रतिरोधदशा इति उच्यते, अग्रे उच्यते तत्। अतः अस्यां प्रतिरोधदशायां देशविशेष अभावबोधकत्वं प्रकृते अस्य प्रमाणस्य वर्तते इति कृत्वा तदंशमादाय देशविशेषः इति इमम् अंशमादाय अस्ति विरोधः इति वर्तते। आचार्य, अत्र विरोधेन प्रतिबन्धकं भवति वा एकस्य ज्ञानस्य इति क्लेशो वा? इदानीम् अत्र प्रतिबन्धकम् इत्यपि वक्तुं न शक्यते। अत्र परस्पर प्रतिबद्ध प्रतिबन्धकभावः इति प्रकृते वक्तुं न शक्यते। यतोहि पश्यतु, प्रमाणद्वय विरोधः खलु प्रकृते अर्थापत्तिः भवति। तर्हि प्रमाणं नाम इदानीं मया उक्तं प्रमा इत्येव अर्थः, ज्ञानद्वयं। तर्हि ज्ञानद्वयम् एकस्मिन् काले अस्ति एव प्रकृते। तर्हि इदानीं परस्पर प्रतिबद्ध प्रतिबन्धकभावरूपः विरोधः न निर्वक्तुं शक्यते। तर्हि अत्र किं निर्वक्तुं शक्यते इति ग्रन्थतः एवम् अस्माकं ग्रन्थं दृष्ट्वा एवम् अस्माकं निर्णयो भवति। पश्यतु, एकस्य प्रमाणस्य निरालम्बनत्वम् आपद्यते, अयमेव विरोधपदार्थः, निर्विषयत्व आपादनम्। एकं प्रमाणं साधारणप्रमाणं देशविशेषसम्बन्धं बोधयति इति स्थितिः, तदेव साधारणप्रमाणं। गणितागममूलं यद् अनुमानप्रमाणं, तेन अनुमानप्रमाणेन प्रकृते देशविशेषसम्बन्धः गृहीतः। अन्यच्च प्रमाणम् इदानीम् अत्र किं करोति? कस्मिंश्चित् देशे अयं नास्ति इति बोधयति। देशविशेषान्तरञ्च यदा न गृहीतं, तर्हि इदानीं देशविशेषांशे यद् जीवनप्रमाणं तद् निर्विषयं भवति। यतोहि अवश्यं जीवनप्रमाणं किञ्चित् जीवनप्रमाणं देशविशेषसम्बन्धमपि अवश्यं बोधयेत्, परन्तु इदानीं देशविशेषस्तु इदानीम् एकः बाधितः अपरश्च न गृहीतः इति देशविशेषांशे निरालम्बनत्वं स्यात्। तर्हि तादृश अन्यतरप्रमाणस्य निरालम्बनत्वमेव अन्यत् प्रमाणं यदि प्रयोजयति, तर्हि तदेव अत्र विरोधः इति निर्वक्तुं शक्यते। परस्पर प्रतिबन्धकभावः न वक्तुं शक्यते, सङ्कोचरूपः बाधः वा अत्र न वक्तुं शक्यते इति अन्ततो गत्वा एतादृशः विरोधः एव ग्रन्थकाराणां विवक्षितः इत्येव ग्रन्थात् अवगम्यते। यद्यपि अत्र कुत्रचित् ग्रन्थान्तरे एतादृशैव विरोधपदार्थः अत्र निर्वक्तव्यः इति कुत्रचित् निरूपणं न उपलब्धं मया, परन्तु यावता विचारस्तु कृतः तावत्पर्यन्तम् अस्माभिः स्वयम् एतावत्तु अवगन्तुं शक्यते, ऊहितुं शक्यते। एतादृशे विरोधः निर्वक्तुं शक्यते। अपि च अत्र प्रमाणयोः विरोधः इत्युक्तं किल, स्मृतिसाधारणस्य प्रमायाः स्वीकारः साधारणायाः शक्येत यत्र साधारण जायमानं ज्ञानं तस्य स्मरणमेव भवति अस्मिन् काले। एवं तर्हि वक्तुं शक्यते, यदि अपेक्षितं तदपि वक्तुं शक्यते इत्येव वक्तव्यम्। यतोहि कुत्रचित् साधारणप्रमाणं यदि स्मरणमेव स्यात्, तर्हि स्मरणेन सह यदि विरोधः वक्तव्यः तदपि वक्तुं शक्यते, तदपि अस्ति, निर्बन्धो नास्ति। यतोहि स्मरणमपि अनुभवपूर्वकमेव भवति। इदानीं सः अनुभवो नास्ति चेदपि विरोधः, पश्यतु इदानीम् अत्र इदं भवता प्रष्टव्यं, प्रमाणद्वय विरोधः कथं करणं भवति, तत् ज्ञानमेव खलु करणम् इत्यपि प्रश्नः भवति। यतोहि लिङ्गं यथा अनुमितिं प्रति न करणं, किन्तु लिङ्गज्ञानं तद्वत् अत्रापि यद्यपि ग्रन्थे नोक्तं, तथापि सः अंशः अत्रापि अस्माभिः अतिदेष्टव्यः। इत्युक्ते प्रमाणद्वय विरोधज्ञानमेव अन्ततो गत्वा अर्थापत्तिप्रमाणमिति वक्तव्यं स्यात्। तर्हि अनयोः प्रमाणयोः विरोधोऽस्ति इति ज्ञानं यस्य वर्तते स एव खलु कल्पयेत्। स्वरूपेण प्रमाणद्वय विरोधः अस्ति चेत् न कोऽपि कल्पयति कञ्चन अंशम्। तर्हि तत्र यः प्रमाणं, तदानीं तादृश प्रमाणद्वय विरोधज्ञानं यदि भवेत्, तर्हि तदानीं स्मरणमेव अपेक्षितमिति नास्ति। पूर्वं जातः यः अनुभवः, तस्य इदानीम् अनेन ज्ञानेन विरोधोऽस्ति इति यत् ज्ञानं तदपि पर्याप्तम्। अतः निर्बन्धस्तु नास्ति। इदानीं स्मरणम् अपि स्वीकर्तव्यमिति, इत्युक्ते स्मरणं स्वीकृत्यैव उपवादनीयम् इति क्लेशस्तु न स्यात् मीमांसकस्य इत्येव भाति।
ग्रन्थे तु निरूपणं नास्ति, स्वबुद्ध्या एव इदम् उक्तं। पश्चात् यदि बाधो अस्ति तर्हि विचारयितुं शक्यते। मङ्गलेन समापयितुं शक्यते। एवम्। अस्तु, तर्हि पुनः श्वः अस्मिन्नेव काले। श्रीगुरुभ्यो नमः। आचार्यमतपाथोद्धौ बालानपि निमीषतां, भीमतां कोऽपि गोपालपोतः